अथ चतुष्षष्ठितमः सर्गः। एवमुक्त्वा तु काकुत्स्थं प्रशस्य च पुनः पुनः पुनरेवापरं वाक्यमुवाच रघुनन्दनः। इमान्यश्वसहस्राणि चत्वारि पुरुषर्षभ रथानां द्वे सहस्रे च गजानां शतमुत्तमम्। अन्तरापणवीथ्यश्च नानापण्योपशोभिताः अनुगच्छन्तु काकुत्स्थं तथैव नटनर्तकाः। हिरण्यस्य सुवर्णस्य नियुतं पुरुषर्षभ आदाय गच्छ शत्रुघ्न पर्याप्तधनवाहनः। बलं च सुभृतं वीर हृष्टतुष्टमनुद्धतं सम्भाषा सम्प्रदानेन रञ्जयस्व नरोत्तम। नैहर्थास्तत्र तिष्ठन्ति न दारा न च बान्धवाः सुप्रीतो भृत्यवर्गस्तु यत्र तिष्ठति राघव। अतो हृष्टजनाकीर्णां प्रस्थाप्य महतीं च मूम् एक एव धनुष्बाणिर्गच्छत्वं मधुनोबनम्। यथा त्वां न प्रजानाति गच्छन्तं युद्धकाङ्क्षिणम् लवणस्तु मधोः पुत्रस्तथा गच्छेरशङ्कितम्। न तस्य मृत्युरन्योऽस्ति कश्चिद्धि पुरुषर्षव दर्शनं योऽभिगच्छेत स बध्यो लवणे नहि। स ग्रीष्म अपयाते तु वर्षारात्र उपागते हन्यास्त्वं लवणं सौम्य स हि कालोऽस्य दुर्मतेः। महर्षींस्तु पुरस्कृत्य प्रयान्तु तव सैनिकाः यथा ग्रीष्मावशेषेण तरेयुर्जाह्नवी जलम्। तत्र स्थाप्य बलं सर्वं नदीतीरे समाहितः अग्रतो धनुषा सार्धं गच्छत्वं लघुविक्रम। एवमुक्तस्तु रामेण शत्रुघ्नस्तान् महाबलान् सेनामुख्यान् समानीय ततो वाक्यमुवाचः। एते वो गणिता वासा यत्र तत्र निवत्स्यथ स्थातव्यं चाविरोधेन यथा बाधा न कस्यचित्। तथा तांस्तु समाज्ञाप्य प्रस्थाप्य च महद्बलम् कौशल्यां च सुमित्रां च कैकेयीं चाभ्यवादयत्। रामं प्रदक्षिणीकृत्य शिरसाभिप्रणम्य च लक्ष्मणं भरतं चैव पाणिपत्य कृताञ्जलिः। पुरोहितं वसिष्ठं च शत्रुघ्नः प्रयतात्मवान् रामेण चाभ्यनुज्ञातः शत्रुघ्नः शत्रुतापनः। प्रदक्षिणमथो कृत्वा निर्जगाम महाबलः। प्रस्थाप्य सेनामथ सोग्रतस्तदा गजेन्द्रवाजिप्रवरौघसङ्कुलाम् उवाच मासं तु नरेन्द्रपार्श्वत स्त्वथ प्रयातो रघुवंशवर्धनः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे चतुष्षष्ठितमः सर्गः।